ॐ नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। आदिशिवसमारम्भां शङ्कराचार्य मध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। नत्वा फणीशं नागेशस्तनुते अर्थप्रकाशकं मनोरमो मार्धदेहं लघुशब्देन्दुशेखरम्। परमादरणीयान् अस्माकं सर्वेषां पूज्यान् स्वामी चरणान् साष्टांगं प्रणिपत्य अद्य द्वितीय दिवसस्य व्याख्यानं प्रारभ्यते। सिद्धांत कौमुद्यां श्रीमता भट्टोजी दीक्षितेन मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते इति मंगलाचरणं कृतं। तत्र पूर्वार्धे यत् प्रथमं पदं वर्तते मुनित्रयम् इति, तत्र भट्टोजी दीक्षितैः द्वितीया विभक्ति कृता वर्तते। मुनित्रयम् इति द्वितीयान्तं पदं। तत्र नमः स्वस्ति स्वाहा स्वधा वसट् अलम नमः स्वस्ति स्वाहा स्वधा वसट् इति सूत्रेण चतुर्थी कुतो न प्रवर्तते इति शंका वारणाय शेखर ग्रंथः इदानीं प्रवर्तते। तत्र शंका कीदृशी अस्ति? मुनित्रयं नमस्कृत्य, अत्र नमस्कृत्य इत्यत्र नमः शब्दः वर्तते। तस्मात् नमः शब्दादि योगे चतुर्थी स्यात् इत्यर्थकेन नमः स्वस्ति स्वाहा स्वधा अलम वषट् योगाच्च इति सूत्रेण अत्र चतुर्थी विभक्त्या भाव्यम्। भट्टोजी दीक्षितेन मुनित्रय शब्दात् द्वितीया विभक्तिः कथं कृता वर्तते इति शंका। यत् नमः स्वस्ति स्वाहा स्वधा अलम वषट् योगाच्च इति सूत्रस्य कीदृशः अर्थः अंगीकृतः? येन अंगीकृतार्थेन अत्र मुनित्रय शब्दात् चतुर्थी विभक्तेः प्राप्तिः वर्तते।
यतोहि सामान्यतया एभिः योगे चतुर्थी स्यात्, अर्थात नमः शब्दादि योगे चतुर्थी स्यात्। अयम् अर्थः यदि उच्येत तर्हि सः अर्थः न इष्ट साधकः। कथं? योगो नाम संबंधः, तर्हि नमः, स्वस्ति, स्वाहा, स्वधा, अलम, वषट् एतेषां शब्दानां संबंधे सति चतुर्थी विभक्तिः भवति। अयम् अर्थः उच्यते। तथा सति हरये नमः, अत्र चतुर्थी विभक्तिः भवितुमर्हति, यतोहि शब्दस्य शब्दान्तरेण सह स्वावधिक पूर्वत्व, स्वावधिक उत्तरत्व एतादृशः द्विविध एव संबंधः भवितुमर्हति। कश्चन शब्दः कस्माच्चित् शब्दात् पूर्वोच्चरितः भवति, कदाचित् परोच्चरितः भवति। इत्युक्ते एकस्य शब्दस्य अनन्तरम् अपरस्य शब्दस्य पूर्वम् उच्चारणं भवति, परं वा उच्चारणं भवति। तर्हि प्रकृतस्थले हरये नमः, अत्र हरिशब्दानन्तरं नमः शब्दस्य उच्चारणं वर्तते। अतः नमः शब्दस्य हरिशब्देन साकं स्वावधिक पूर्वत्व संबंधः अस्ति। अत्र चतुर्थी विभक्तिः वक्तुं शक्यते, किन्तु यत्र चतुर्थी विभक्तिः नेष्टा तत्रापि एतादृशार्थ स्वीकारे चतुर्थ्याः प्रसंगस्य, यथा हरये नमः काश्यां, तर्हि यथा हरिशब्दानन्तरं नमः शब्दस्य प्रयोगात् नमः शब्दस्य हरिशब्देन साकं स्वावधिक पूर्वत्व संबंधः वर्तते, तद्वदेव काशी इति शब्देन साकमपि हरिशब्दस्य नमः शब्दस्य स्वावधिक उत्तरत्व संबंधः अस्त्येव। तर्हि नमः शब्दादि योगे चतुर्थी विभक्तिः भवति। अयम् अर्थः यदि उच्येत तथा सति हरये नमः काश्याम् इत्यादिषु स्थलेषु काशी शब्दादपि चतुर्थी विभक्तेः प्राप्तिः स्यात्। तत्र तु चतुर्थी विभक्ति नेष्टा, अतः मुनित्रय शब्दात् चतुर्थी विभक्तेः प्राप्त्यर्थं नमः, स्वस्ति, स्वाहा, स्वधा, अलम, वषट् योगाच्च इति सूत्रस्य निष्कृष्टः निर्दुष्टः अर्थः वक्तव्यः। स च कः? तर्हि उच्यते नमः स्वस्ति इति सूत्रस्य निर्दुष्टः अर्थः नमः पद प्रयोज्य विषयता निरूपित विषयता प्रयोजक तात्पर्य विषयी भूतात् प्रातिपदिकात् चतुर्थी, अयम् अर्थः। तर्हि एतादृशार्थ स्वीकारेण हरये नमः काश्याम् इत्यत्र चतुर्थी विभक्तेः प्राप्तिः नास्ति। कथं? नमः पद प्रयोज्य विषयता निरूपित विषयता प्रयोजक तात्पर्य विषयी भूतं प्रातिपदिकं हरि इति प्रातिपदिकमेव वर्तते, न तु काशी इति प्रातिपदिकम्।
तस्मात् काशी शब्दात् चतुर्थी विभक्तेः प्राप्तिः नास्ति। यदि तु काशीम् उद्दिश्य नमस्कारः विधीयते तदा हरये काश्यै च नमः इति प्रयोगस्तु इष्ट एव। किन्तु यदा काशीम् उद्दिश्य नमस्कारेच्छा नास्ति तदानीन्तनकाले हरये नमः काश्याम् इत्यादि प्रयोगेषु काशी शब्दात् चतुर्थी विभक्तेः प्राप्तिः नास्ति। प्रकृतस्थले मुनित्रयम् इत्यत्र नमः पद प्रयोज्य विषयता निरूपित विषयता प्रयोजक तात्पर्य विषयी भूतं प्रातिपदिकं मुनित्रय इति प्रातिपदिकं। तस्मात् चतुर्थी विभक्तेः प्राप्तिः वर्तते। प्राप्ता चतुर्थी भट्टोजि दीक्षितेन कथन्न कृता इति प्रश्नः। तस्य प्रश्नस्य समाधानम् उपपद विभक्तेः कारक विभक्तिर् बलीयसी इत्यनया परिभाषया उपपद विभक्ति अपेक्षया कारक विभक्तेः बलवत्वात् अत्र उपपद विभक्तिं बाधयित्वा कारक विभक्तिरेव प्रवर्तते। तर्हि इदानीं प्रश्नस्य यत् कानाम् उपपद विभक्तिः कानां कारक विभक्तिः सिद्धान्ते तु चतुर्थ्याः उपपद विभक्तित्वं द्वितीयायाः कारक विभक्तित्वम् उपपादनीयं वर्तते। यावत् लक्षणं न क्रियते तावत् वैपरीत्येनापि वक्तुं शक्यते। द्वितीया उपपद विभक्तिः चतुर्थी कारक विभक्ति इति कुतो न वक्तुं शक्यते। अतः उपपद विभक्तेः लक्षणं कारक विभक्तेश्च लक्षणम् अवश्यं वक्तव्यम्। यदा लक्षणम् उच्यते तदा उपपद विभक्ति लक्षण लक्षितम् उपपद विभक्तिरेव कारक विभक्ति लक्षण लक्षितम् कारक विभक्तिरेव। तर्हि उपपद विभक्तेः किं लक्षणं? तर्हि उच्यते क्रियाकारक भाव संबंधेतर संबंधोपस्थापिका विभक्तिः उपपद विभक्तिः। यद्वा पदम आश्रित्य जायमाना विभक्तिः उपपद विभक्तिः। यथा राज्ञः पुरुषः हरये नमः। अत्र हरये नमः इत्यत्र हरिशब्दात् या चतुर्थी विभक्ति आगता वर्तते सा उपपद विभक्तिः। कथं? तर्हि प्रथमं लक्षणमस्ति उपपद विभक्तेः क्रियाकारक भाव संबंधेतर संबंधोपस्थापिका विभक्तिः उपपद विभक्तिः। हरये नमः इत्यस्मात् वाक्यात् कीदृशः बोधः जायते? हर्युद्देश्यक नमस्कारः, हरिम् उद्दिश्य नमस्कारः क्रियते। तर्हि हरये नमः इत्यस्मात् वाक्यात् हर्युद्देश्यक नमस्कार रूपार्थस्य प्रतीतिः भवति। तर्हि अत्र हरिपदार्थस्य नमस्कार पदार्थेन साकं स्वोद्देश्यकत्व रूपः संबंधः। नमस्कारं प्रति हरिपदार्थः उद्देश्यं भवति, अतः स्वोद्देश्यकत्व रूपः संबंधः अत्र वर्तते। तर्हि अयं संबंधः
क्रियाकारक भाव संबंधेतर संबंधः। यह संबंधः क्रियाकारक भावात् अतिरिक्तः संबंधः भवति, सः संबंधः क्रियाकारक भावेतर संबंधः कथ्यते। ग्रामं गच्छति इत्यत्र तु ग्राम पदार्थस्य गमनक्रियया साकं क्रिया कर्म कारक भाव रूप संबंधः वर्तते। अतः अयं संबंधः क्रियाकारक भाव रूप संबंधः। किन्तु उद्देश्यत्व संबंधः क्रियाकारक भाव रूप संबंधः नास्ति। अतः क्रियाकारक भाव संबंधेतर संबंधः उद्देश्यत्व रूपः संबंधः, तस्य संबंधस्य उपस्थापिका विभक्तिः वर्तते चतुर्थी विभक्ति। अतः इयं चतुर्थी उपपद विभक्तिः। अत्र भवतां प्रश्नः स्यात्, चतुर्थी विभक्ति क्रियाकारक भावेतर संबंधोपस्थापिका वर्तते इत्यत्र किं प्रमाणं? तर्हि सर्वाः अपि उपपद विभक्तयः षष्ठीं बाधित्वा प्रवर्तन्ते। तर्हि षष्ठी विभक्ति कस्मिन् अर्थे भवति? संबंधे अर्थे। षष्ठी विभक्ति विधायकं सूत्रं षष्ठी शेषे। तर्हि शेषो नाम कारक प्रातिपदिकार्थ व्यतिरिक्तः स्वस्वामी भावादि संबंधः शेषः, तत्र षष्ठी स्यात्। तर्हि षष्ठी विभक्ति संबंधे अर्थे एव विधीयते। तर्हि अधुना तद अपवादभूता विभक्तिः अपि संबंधम अर्थम एव बोधयेत्। तदतिरिक्तम अर्थम बोधयेत् चेत् समान विषयकत्वाभावात् उत्सर्गापवाद भाव एव न स्यात्। अतः सर्वाः अपि उपपद विभक्तयः संबंधम एव बोधयन्ति। एवंच नमः स्वस्ति स्वाहा स्वधा अलम वषट् योगाच्च इति सूत्रेण विधीयमाना चतुर्थी उपपद विभक्तिः कर्मणि द्वितीया इति सूत्रेण विधीयमाना विभक्तिः कारक विभक्तिः। कारक विभक्तेः लक्षणं क्रिया कारक भाव संबंधोपस्थापिका विभक्तिः कारक विभक्तिः। ग्रामं गच्छति इत्यत्र कर्मणि द्वितीया इति सूत्रेण विधीयमानया द्वितीयया क्रियाकारक भाव रूप संबंधः बोध्यते। अतः कर्मणि द्वितीया इति सूत्रेण विधीयमाना विभक्तिः कारक विभक्तिः। अत्रापि भवतां शंका स्यात्, यत् द्वितीया विभक्ति क्रियाकारक भाव रूप संबंधं बोधयति इत्यत्र किं प्रमाणम्? तर्हि अत्र शेखरकारैः कारक प्रकरणे स्वयमेव वक्ष्यते सर्वकर्म विहित द्वितीयानां कर्मत्व शक्तिमान अर्थः का क्रियाकारक भाव संबंधश्च तदर्थः। सर्वकर्म विहित द्वितीयानां कर्मत्व शक्तिमान अर्थः क्रियाकारक भावश्च तदर्थः। अस्य शेखर ग्रंथस्य अयम् आशयः सर्वकर्म विहित द्वितीयानाम्। अधुना कर्म भेदः भवद्भिः भूषणसारे अत्र कारक प्रकरणे च अधिगतो वर्तते। सामान्यतया कर्म द्विविधम्, ईप्सितम् अनीप्सितं च। तर्हि ईप्सित कर्मण्यपि द्वितीया भवति,
अनीप्सित कर्मणि विषम भुंक्ते इत्यत्रापि द्वितीया भवति। एवमेव द्वेष्यम् उदासीनं निवर्त्यं विकार्यम् एते सर्वेपि कर्मभेदाः वर्तन्ते। तत्र सर्वत्रापि कर्मणि द्वितीया एव भवति। तर्हि सर्वकर्म विहित द्वितीयानां कर्मत्व शक्तिमान अर्थः। द्योत्यः अर्थः कर्मत्व शक्तिमान, वाच्यः अर्थः क्रियाकारक भाव संबंधः। तर्हि द्वितीया विभक्तेः वाच्यः अर्थः क्रियाकारक भाव रूप संबंधः अस्ति इति शेखरकृता कारक प्रकरणे स्वयमेव वक्ष्यते। किंच भगवता पतंजलिना महाभाष्ये द्वितीयाश्रितातीत पतित गतात्यस्त प्राप्तापन्नैः कृष्णं श्रितः इत्यत्र क्रियाकारक भाव संबंधस्योपस्थापिका द्वितीया इति कंठरवेण उक्तम। तद्भाष्य प्रामाण्यादपि द्वितीया विभक्तेः क्रियाकारक भाव रूप संबंधः अस्ति इति निश्चीयते। एवंच द्वितीया विभक्ति क्रियाकारक भाव रूप संबंधस्य उपस्थापिका अस्ति। अतः कर्मणि द्वितीया इति सूत्रेण विधीयमाना द्वितीया कारक विभक्तिः। तर्हि कारक विभक्तिः उपपद विभक्ति अपेक्षया बलवती भवति। तर्हि अत्र प्रकृत स्थले नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च इति सूत्रेण या चतुर्थी विभक्तिः प्राप्ता सा उपपद विभक्तिः, कर्मणि द्वितीया इति सूत्रेण या द्वितीया विभक्तिः प्राप्ता सा कारक विभक्तिः। उपपद विभक्ति अपेक्षया कारक विभक्ति बलवती भवति। अतः चतुर्थीं बाधित्वा द्वितीया एव मुनित्रय शब्दात् प्रवर्तते इत्यभिप्रायेण दीक्षितैः मुनित्रय शब्दात् द्वितीया एव कृता, चतुर्थी न कृता। अत्र इदानीं विचारः यत् मुनित्रय शब्दात् कथं द्वितीया विभक्तेः प्राप्ति वर्तते, कथं वा चतुर्थी विभक्तेः प्राप्ति अस्ति। तर्हि यदा मुनित्रय पदार्थस्य नमः पदार्थे अन्वयः तदा मुनित्रय शब्दात् चतुर्थी विभक्तेः प्राप्तिः अस्ति। यदा तु क्रीधात्वर्थे फले मुनित्रय पदार्थस्य अन्वयः तदा क्रीधातुपस्थाप्य व्यापारजन्य फलाश्रयः मुनित्रय पदार्थः भवति। अतः तस्य कर्मत्वात् कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तेः प्राप्तिः अस्ति इति वस्तुस्थितिः। तर्हि इदानीं प्रश्नः स्यात् यदा मुनित्रय पदार्थस्य नमः पदार्थे अन्वय विवक्षा तदानीं चतुर्थी भविष्यति। यदा मुनित्रय पदार्थस्य क्रीधातुपस्थाप्य व्यापारजन्य फले अन्वय विवक्षा तदा द्वितीया विभक्तिः भविष्यति। एवंच अत्र भट्टोजि दीक्षितस्य क्रीधातुपस्थाप्य व्यापारजन्य फले एव अन्वय विवक्षा वर्तते। अतः तादृशान्वय विवक्षायां
केवलं द्वितीया विभक्तिरेव प्राप्नोति, चतुर्थी विभक्तेः प्राप्तिरेव नास्ति, तर्हि चतुर्थी विभक्तिवारणाय उपपद विभक्तेर उपपद विभक्तेः कारक विभक्तिर बलीयसी इति समाधानं नैव अपेक्षते। तर्हि कथं शेखरकृद्भिः कारक विभक्ति इत्युक्तम् इति प्रश्नः। तस्य समाधानम् उच्यते यत् द्योतकवाचक पद समभिव्यहारे उभय पद प्रयोज्य विषयता एककालावच्छेदेन स्वीक्रियते। अत्र नमस्कृत्य इत्यत्र नमः इति द्योतकमस्ति, क्रियावाचकः वर्तते। तर्हि द्योतकवाचक पद समभिव्यहारे मुनित्रय इत्यस्य द्योतकवाचक पद समभिव्यहारः अस्ति। समभिव्यहारो नाम पूर्वापर्येणोच्चारणम्। तर्हि नमस्कृ इत्यनेन सह मुनित्रय इत्यस्य समभिव्यहारः अस्ति पूर्वोच्चरितत्वात्। अतः द्योतकवाचक पद समभिव्यहारे उभय पद प्रयोज्य विषयता एक कालावच्छेदेन स्वीक्रियते। एवंच अधुना नमः इति द्योतकं वर्तते, क्री धातुः वाचकः वर्तते। सर्वत्र सोपसृष्ट धातु स्थले गति संज्ञक समभिव्याहृत धातु स्थले धातुः वाचकः अनुभूयते इत्यादौ भवद्भिः अधीतं स्यात्। अनुः द्योतकः, भूधातुः वाचकः। एवमेव यत्र गति समभिव्याहृत धातुः वर्तते उररीकृत्य इत्यादौ, तत्रापि उररी इति द्योतकः, क्री धातुः वाचकः। तर्हि अत्र प्रकृतस्थले नमः शब्दोपि द्योतकः अस्ति। तस्य उर्यादिच्वी डाचश्च इति सूत्रेण गतिसंज्ञा कृता वर्तते। अतः गतिसंज्ञकत्वात् अयमपि द्योतकः अस्ति। तर्हि द्योतकः शब्दः नमः, वाचकः क्री धातुः, द्योतक वाचक पद समभिव्यहारः अस्ति मुनित्रय शब्दे। तर्हि अत्र उभय पद प्रयोज्य विषयता इत्युक्ते नम पद प्रयोज्य विषयतापि क्री पद प्रयोज्य विषयतापि एक कालावच्छेदेन मुनित्रय पदार्थे आगता। अतः एक कालावच्छेदेनैव चतुर्थी विभक्तेः द्वितीया विभक्तेः च प्राप्ति वर्तते। तर्हि अधुना एक कालावच्छेदेन यदि विभक्तिद्वयं प्राप्नोति तर्हि कतरया विभक्त्या भाव्यम् इति प्रश्नः समुदेत्येव। तस्य प्रश्नस्य समाधानाय कारक विभक्तेर बलवत्वात् द्वितीया इति शेखर ग्रन्थः संगत एव। अत्र चतुर्थी विभक्तेः वारणाय यत्नः अपेक्षते। स च यत्नः कः इति प्रदर्शयितुं शेखरकृद्भिः उपपद विभक्तेर बलवत्वात् द्वितीया इत्युक्तम्। तदुपरि यः पूर्व पक्षी वर्तते प्रश्नकर्ता, स किं चिन्तयति, अत्र भट्टोजिदीक्षितेन द्वितीया कृता, अतः केवलं द्वितीया विभक्तेः एव प्राप्ति अस्ति, चतुर्थी विभक्तेः प्राप्तिः न वर्तते। तर्हि सिद्धान्तिना
उभयोः विभक्त्योः प्राप्तिः अस्ति तत्र द्वितीया एव बलवत्वात् प्रवर्तते चतुर्थी न प्रवर्तते इति दर्शयितुं सिद्धान्ती उद्यतः अस्ति। पूर्वपक्षीणाम् आशयः केवलं द्वितीया एव अत्र प्रवर्तते चतुर्थी विभक्तेः प्राप्तिरेव नास्ति, तदर्थं पूर्वपक्षी यतते। तर्हि अधुना सिद्धान्तिना समाधानं दत्तं यद् द्योतकवाचक पद समभिव्यहारे उभय पद प्रयोज्य विषयतायाः एककालावच्छेदेन एकत्र सत्वात् मुनित्रय शब्दात् चतुर्थी विभक्तेः द्वितीया विभक्तेश्च प्राप्तिः अस्ति। तदुपरि पूर्वपक्षी पुनः आशंकते यत् अत्र चतुर्थी विभक्तेः प्राप्तिः नास्ति। कथं न चतुर्थी विभक्तेः प्राप्तिः? तर्हि नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च इति सूत्रे नमः इति विशिष्ट रूपोपादानम् अस्ति। पूर्वपक्षी एवं चिन्तयति। तर्हि विशिष्ट रूपोपादानं यत्र भवति तत्र अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् अस्याः परिभाषायाः उपस्थितिः भवति। तर्हि नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च इति सूत्रे नम इत्यस्य विशिष्ट रूपोपादानत्वात् अत्रापि अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् अस्याः परिभाषायाः प्रवृत्तिः स्यात्। तेन सूत्रस्य अर्थः स्यात् अर्थवान् नमः शब्दस्य योगे चतुर्थी स्यात्। अर्थवान् यः नमः शब्दः तद्योगे चतुर्थी स्यात्। हरये नमः इत्यत्र अर्थवान् नमः शब्दः अस्ति, अतः तद्योगात् हरिशब्दात् चतुर्थी सिद्ध्यति। किन्तु नमस्कृत्य इत्यत्र नमः शब्दः अर्थवान् न वर्तते। कथं न अर्थवान् अस्ति? तर्हि नमस्कृत्य इति पदं समस्तं वर्तते। अत्र कथं समासः अस्ति तदर्थं नमस्कृत्य इति शब्दस्य प्रक्रिया ज्ञातव्या। नमः शब्दः उर्यादिगण पठितः वर्तते। तस्य उर्यादिच्वी डाचश्च इति सूत्रेण गतिसंज्ञा भवति। एवंच गतिसंज्ञक नमः शब्द पूर्वक क्री धातोः समान कर्तृकयोः पूर्वकाले इति सूत्रेण क्वा प्रत्ययः। तदनन्तरं कुगति प्रादयः इति सूत्रेण समासः। समासानन्तरं समासेन पूर्वोक्तो ल्यप् इति सूत्रेण त्वः स्थाने ल्यवादेशे अनुबन्धलोपे हरस्वस्य पिति कृति तुक् इति सूत्रेण तुगागमे नमः क्री त य इति नमस्पुरुषोर्गत्योः इति सूत्रेण विसर्गस्य स्थाने सत्वे कृते नमस्कृत्य इति शब्दः सिद्ध्यति। अधुना अत्र कुगति प्रादयः इति सूत्रेण समासः कृतः। अन्यथा समासेन पूर्वोक्त यदि समासः न स्यात् तथा सति समासेन पूर्वोक्तो ल्यप् इति सूत्रेण क्वः स्थाने ल्यवादेशः न स्यात्। तर्हि समासः यदि अस्ति तर्हि वैयाकरणैः समासे विशिष्टा शक्तिः स्वीक्रियते। एकार्थी भाव रूपा शक्तिः समासे वैयाकरणैः स्वीक्रियते। यदि एकार्थी भाव रूपा शक्तिः तत्र स्वीक्रियेत तथा सति समुदायस्यैव अर्थवत्वम् अस्ति। तद् घटकस्य
पदस्य अर्थवत्वं न वर्तते, तर्हि अत्र नमस्कृ इत्यस्य अर्थवत्वम् अस्ति, तद घटकस्य नमः इत्यस्य अर्थवत्वं नास्ति। एवञ्च अत्र नमस्कृत्य घटक नमः शब्दः अर्थवान् नास्ति इति कृत्वा नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च इति सूत्रेण चतुर्थी विभक्तेः प्राप्तिरेव नास्ति, केवलं द्वितीया एव प्राप्नोति। अतः चतुर्थी विभक्तेः अप्राप्तत्वात् तां चतुर्थीं वारयितुं कारक विभक्तेर बलवत्वात् द्वितीया इति उच्यते। तस्य समाधानं सिद्धान्तिभिः उच्यते यत् सत्यं समासे वैयाकरणैः एकार्थी भाव रूपा शक्तिः स्वीक्रियते, किंतु नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च इति सूत्रे नमः इति विशिष्ट रूपोपादानं नास्ति। कथं विशिष्ट रूपोपादानं नाम आनुपूर्व्यवच्छिन्न विषयता प्रयोजकत्वं विशिष्ट रूपोपादानत्वम्। तर्हि नम इत्यत्र आनुपूर्वी नकारोत्तरवर्ती अकारोत्तरवर्ती मकारोत्तरवर्ती अत्वरूपानुपूर्वी तादृशानुपूर्व्यवच्छिन्न विषयता प्रयोजकः नमः शब्दः नास्ति। यदि आनुपूर्व्यवच्छिन्न विषयता प्रयोजकत्वमेव तस्य स्वीक्रियेत, तथा सति यत्र विसर्गः नास्ति नाम अच्युताय सूत्रे यथा नमः शब्दः पठितः तादृश एव नमः शब्दः यदि लक्ष्येऽपि स्यात् तदा एव चतुर्थी वक्तुं शक्यते। तर्हि नाम अच्युताय इत्यत्र तु चतुर्थी भविष्यति, यतोहि नमः शब्द अत्र यथा सूत्रे पठितः तद्वत् लक्ष्येऽपि प्राप्यते। किन्तु यत्र नमः शब्दे विकारः जातः नमोस्त्वनन्ताय नमोस्तु अच्युताय, अत्र नमोस्तु यत्र संधि कार्यं जातं तत्र चतुर्थी न स्यात्, यतोहि सूत्रस्थ नमः शब्देन अस्य विकृतस्य नमः शब्दस्य ग्रहणं नैव संभवति। यदि संभवति उच्यते तदा तस्य विशिष्ट रूपोपादानत्वं नास्ति, यतोहि सर्वदा नमः शब्द सूत्रस्थः नमः शब्दः न अ म अ एतादृशीम् आनुपूर्वीमेव न बोधयति। तथा बोधयेत् चेत् नम अच्युताय हरये नमः इत्यादौ एव चतुर्थी स्यात्, यत्र विकारः जातः नमो नमोस्तु अच्युताय नमोस्त्वनन्ताय इत्यादिषु प्रामाणिक प्रयोगेषु चतुर्थी नैव स्यात्। अतः नम इति आनुपूर्व्यवच्छिन्न विषयता प्रयोजकं पदं नास्ति इति एकं समाधानं। द्वितीयं समाधानम् अस्तु तुष्यतु दुर्जन न्यायेन यदि तस्य विशिष्ट रूपोपादानत्वम् अंगीक्रियते तथा सति मुनित्रयं नमस्कृत्य इत्यत्र चतुर्थी विभक्तेः प्राप्तिः अस्त्येव, तदापि प्राप्तिः अस्ति। कथम्? आवश्यं वैयाकरणैः समासे एकार्थी भाव रूपा शक्तिः स्वीक्रियते, किन्तु अत्र
जहत् स्वार्था वृत्तिः नास्ति, यतोहि जहत् स्वार्था तु तत्रैव रूढिर्यत्र विरोधिनी, यत्र अवयवार्थस्य समुदायार्थेन साकं विरोधः तत्रैव जहत् स्वार्था वृत्ति स्वीक्रियते। यथा अश्वगंधा, रथंतर, नूपुर, कुशल इत्यादि शब्देषु अत्र अवयवार्थ, यथा एकत्र उदाहरणं वदामि, कुशल इत्यत्र कुशान् लाति इति कुशल, तर्हि कुशकर्मक लवनकर्ता इति अवयवार्थः। समुदायार्थस्तु दक्ष, कुशल इत्युक्ते दक्ष। तर्हि समुदायार्थेन साकम् अवयवार्थस्य विरोधः वर्तते, अतः कुशल शब्दे यत् स्वार्था वृत्ति अंगीक्रियते। एवमेव अश्वगंधा, अश्वगंधा इत्यत्र अश्वगंधा इत्यनेन औषधी विशेषः बोध्यते, किन्तु यदा अवयवार्थः चिन्त्यते तर्हि बाजिशाला, अश्वशाला अयमर्थः। तर्हि अवयवार्थेन साकं समुदायार्थस्य विरोधः अस्ति, अतः अश्वगंधा शब्दे यत् स्वार्था वृत्ति। यत्र तु अवयवार्थस्य समुदायार्थेन साकं विरोधः नास्ति, राजपुरुषः, तत्र तु अजहत् स्वार्था वृत्तिरेव अंगीक्रियते। अवयवार्थः राजपुरुष इत्यत्र राजसंबंधी पुरुषः, समुदायार्थोऽपि राजसंबंधी पुरुषः, तर्हि अवयवार्थस्य समुदायार्थेन साकं विरोधः नास्ति। तादृशस्थले अजहत् स्वार्था वृत्ति एव अंगीक्रियते। अजहत् स्वार्थायां वृत्तिपक्षे तु समास घटकस्य पदस्यापि अर्थवत्वं भवत्येव। अतः अत्र नमः शब्दः, नमस्कृत्य घटक नमः शब्दः अर्थवान् अस्त्येव। अतः अर्थवन् नमः शब्द योगात् नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च इति सूत्रेण चतुर्थी विभक्तेः प्राप्तिः अस्त्येव। तां चतुर्थीं वारयितुं नागेश भट्टः लघु शब्देन्दुशेखरे कारक विभक्तेर् बलवत्वात् द्वितीया इत्युक्तम्। तदुपरि पुनः पूर्वपक्षी प्रश्नं करोति यत् अस्तु पुनः अपि चतुर्थी विभक्तेः प्राप्तिः न वर्तते, कथं? नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च इति सूत्रे नमः शब्देन का साकं स्वस्ति, स्वाहा, स्वधा इत्यादि शब्दानामपि पाठः वर्तते। स्वस्ति शब्दः स्वरादिगण पठितः, नमः शब्दस्य स्वरादिगणेपि पाठः अस्ति, एवञ्च उर्यादिगणेपि पाठः वर्तते। उभयत्रापि पाठः अस्ति, किन्तु स्वस्ति शब्दस्य तु केवलं स्वरादिगणे एव पाठः। तर्हि एका परिभाषा वर्तते, सहचरिता सहचरितयोः सहचरितस्यैव ग्रहणम्। तर्हि स्वस्ति शब्द साहचर्येण नमः शब्दः स्वरादिगण पठित एव इह सूत्रे ग्रहिष्यते। तेन कः अर्थः स्यात्? स्वरादिगण पठित नमः शब्द योगे चतुर्थी। हरये नमः, अच्युताय नमः इत्यादौ स्वरादिगण पठित नमः शब्द योगः अस्ति, तत्र चतुर्थी विभक्ति भविष्यति। किंतु अत्र चतुर्थी विभक्ति न भविष्यति।
तस्य समाधानम् उच्यते। चतुर्थी विभक्ति कथन न भविष्यति तर्हि स्वरादिगण पठितत्वाभावात्। तर्हि अस्य समाधानम् उच्यते यत् सहचरिता सहचरितयोः सहचरितस्यैव ग्रहणम् इयं परिभाषा अनित्या। अतः अनित्यत्वात् अस्याः परिभाषायाः नमः स्वस्ति इति सूत्रे प्रवृत्तिः न भविष्यति। सहचरिता परिभाषा अनित्या अस्ति, तस्य अन्यत्र फलं प्रतिपादितं वर्तते। अस्याः परिभाषायाः अनित्यत्व ज्ञापकं तु कृत्वर्थग्रहणमेव। द्विस्त्रिश्चतुरिति कृत्वर्थे इति सूत्रे कृत्वर्थग्रहणमेव अस्याः परिभाषायाः अनित्यत्व ज्ञापकम्। अतः परिभाषा नित्यत्वात् स्वाहा इति सूत्रे प्रवृत्तिः न स्यात्। द्वितीयं समाधानं यदि परिभाषायाः प्रवृत्तिः स्यात् तर्हि भट्टिकाव्ये रावणाय नमस्कुर्यात्। अत्र रावणाय इत्यत्र चतुर्थी कृता वर्तते। तत्र नमः शब्दः स्वरादिगण पठितः नास्ति, उर्यादिगण पठित एव। अतः यदि स्वरादिगण पठित नमः शब्द योगे एव चतुर्थी स्यात् तर्हि रावणाय नमस्कुर्यात् इति भट्टि प्रयोगे रावण शब्दात् चतुर्थी न स्यात्, यतो हि नमस्कुर्यात् इत्यत्र नमः शब्दस्य उर्यादिगण पठितत्वात्। नमस्कुर्यात् इत्यत्र नमः शब्दः उर्यादिगण पठितः अस्ति, तत्र किं प्रमाणं? तर्हि उच्यते यत् तत्र नमस्कुर्यात् इत्यत्र नमस् इत्यत्र षत्वं कृतं वर्तते। नमस्पुरुषोर्गत्योः इति सूत्रेण षत्वं सत्वं कृतं वर्तते। तदेव ज्ञापयति अयम् उर्यादिगण पठितः। यतो हि गतिसंज्ञकस्य गतिसंज्ञक शब्द घटक विसर्गस्य स्थाने सत्वं, तर्हि गतिसंज्ञा विधायकं सूत्रमस्ति उर्यादि च्विडाचश्च। अनेन सूत्रेण उर्यादिगण पठित शब्दस्यैव गतिसंज्ञा विधीयते। तर्हि रावणाय नमस्कुर्यात् इत्यत्र नमः शब्दः यदि स्वरादिगण पठितः स्यात् तर्हि तस्य गतिसंज्ञा न स्यात्। अतः गतिसंज्ञकत्वाभावात् नमस्पुरसोर्गत्योः इति सूत्रेण विसर्गस्य स्थाने सत्वमपि न स्यात्। सत्वं च कृतं वर्तते, तेन ज्ञायते नमस्कुर्यात् इत्यत्र नमः शब्दः उर्यादिगण पठित एव। साहचर्य परिभाषाम् आश्रित्य स्वरादिगण साहचर्येण नमः शब्दः अपि स्वरादिगण पठित एव गृह्येत। तथा सति रावणाय नमस्कुर्यात् इत्यत्र नमः शब्दस्य उर्यादिगण पठितत्वात् स्वरादिगण पठितत्वाभावेन तद्योगे चतुर्थी न स्यात्। एवञ्च भट्टि प्रयोगस्या संगति स्यात्। तदनुरोधेन साहचर्य परिभाषायाः अनित्यत्वं प्रकल्प्य उभय साधारणस्य नमः शब्दस्य नमः स्वस्ति स्वाहा स्वधा अलम्ब सट् योगाच्च इति सूत्रे ग्रहणम् अस्ति इति स्वीकार्यम्। तथा च उर्यादिगण पठित नमः शब्द योगेपि चतुर्थी भविष्यति। स्वरादिगण पठित नमः शब्द योगेपि चतुर्थी भविष्यति। एवञ्च नमस्कृत्य इत्यत्र नमः शब्दस्य उर्यादिगण पठितत्वेपि तद्योगे चतुर्थी प्राप्ता एव। सा चतुर्थी कथं न भवति इति शङ्कायाः समाधानाय
कारक विभक्तेर बलवत्वात् द्वितीया इति शेखर ग्रंथः संगच्छते एव। तदुपरि पुनः पूर्व पक्षी आशंकते यत् अस्तु अत्र द्वितीया विभक्तिः उपपद विभक्तिं बाधयित्वा प्रवर्तते इति भवता सिद्धान्तिना उच्यते, किन्तु अधुना द्वितीयामपि परत्वात् बाधित्वा कर्तृकर्मणोः कृति इति सूत्रेण षष्ठी विभक्तेः प्राप्तिः अस्ति। कर्तृकर्मणोः कृते इति सूत्रस्य अर्थः कृत् प्रत्ययस्य या प्रकृतिः तदुपस्थाप्यः यः अर्थः तन्निरूपितं यत् कर्तृत्वं कर्मत्वं तद्वाचकात् प्रातिपदिकात् षष्ठी भवति। यथा जगतः कर्ता, अत्र कृत् प्रत्ययः त्रिच् प्रत्ययः तस्य प्रकृतिः वर्तते क्री धातु, तदुपस्थाप्यः अर्थः उत्पत्ति अनुकूलो व्यापारः, तन्निरूपितं कर्तृत्वं कर्मत्वम् एतत् ग्राह्यं। तर्हि जगतः कर्ता इत्यत्र क्री धातुपस्थाप्य उत्पत्ति रूप फल निरूपित कर्मत्वं जगति अस्ति। तादृश कर्मत्व वाचकं प्रातिपदिकं जगदिति प्रातिपदिकं, तस्मात् षष्ठी भवति। अत्र प्रकृतस्थले कृत् प्रत्ययः वर्तते, कृतिः क्री धातु, तदुपस्थाप्यः अर्थः नमस्कारानुकूलो व्यापार रूपः अर्थः। तत्र नमस्कार रूप फलमपि प्रविष्टं, तन्निरूपितं कर्मत्वं मुनित्रयनिष्ठं, तद्वाचकं प्रातिपदिकं मुनित्रय इति प्रातिपदिकं, तस्मात् कर्तृकर्मणोः कृति इति सूत्रेण षष्ठी विभक्ति अत्र स्यात्। परत्वा सा षष्ठी कथं न भवति? तर्हि सिद्धान्तिना समाधीयते यत् षष्ठी विभक्तेः बाधकं सूत्रं वर्तते न लोकाव्ययनिष्ठा खलर्थत्रीणाम् इति सूत्रम्। अत्र अनेन सूत्रेण षष्ठी विभक्तेः निषेधः क्रियते, यतोहि नमस्कृत्य इति अव्ययं वर्तते, एवञ्च कृद अव्यय योगे अनेन सूत्रेण षष्ठी विभक्तेः निषेधः क्रियते। तर्हि अत्र यत् कृदन्त तदादि वर्तते नमस्कृत्य इति तत् अव्यय संज्ञकम् अस्ति, अतः न लोकाव्ययनिष्ठा खलर्थत्रीणाम् इति सूत्रेण षष्ठी विभक्तेः बाधात् अत्र द्वितीया एव प्रवर्तते। तर्हि एतावता प्रबन्धेन मुनित्रय शब्दात् द्वितीया एव भवति, चतुर्थी न भवति इति सिद्धान्तिना समाहितं। तदुपरि पुनः पूर्वपक्षी वदति यत् उपपद विभक्तेः कारक विभक्ति बलीयसी इति भवद्भिः उच्यते। तत्र हेतुः न भवता प्रदर्शितः। हेतु यदि न प्रदर्श्यते चेत् कारक विभक्तेर उपपद विभक्तिर बलीयसी इति वैपरीत्येनापि वक्तुं शक्यते। उपपद विभक्ति अपेक्षया कारक विभक्तिः बलवती भवति इति भवता सिद्धान्तिना उच्यते। मया वक्ष्यते कारक विभक्ति अपेक्षया उपपद विभक्ति बलवती भवति, तत्र का वाचो युक्तिः? विनिगमकं नास्ति, अतः तदर्थम् आवश्यं हेतुः प्रदर्शनीयः। तर्हि अत्र हेतुः कः वर्तते? तर्हि सिद्धान्तिना उच्यते भगवतः भाष्यकारस्य इत्युक्ते नागेशमते भगवतः भाष्यकारस्य इदं वचनमस्ति उपपद विभक्तेः कारक विभक्ति वलीयसी इयं वाचिनिकी इति अग्रे नागेशभट्टैः स्वयमेव वक्ष्यते। अतः भगवतः भाष्यकारस्य वचन प्रामाण्यादेव अत्र
उपपद विभक्ति अपेक्षया कारक विभक्तिः बलवती भवति इति अस्माभिः निर्णीयते। कैयट मते अंतरंगत्वात् उपपद विभक्ति अपेक्षया कारक विभक्तिः बलवती भवति अंतरंगत्वात्। उपपद विभक्ति बहिरंगा, कारक विभक्ति अंतरंगा एवं असिद्धम बहिरंगम अंतरंगे। अंतरंगे कार्ये कर्तव्ये बहिरंगम असिद्धम भवति। अधुना कारक विभक्ति अंतरंगा वर्तते, उपपद विभक्ति बहिरंगा वर्तते, तर्हि कथम कारक विभक्तेः अंतरंगत्वम् उपपद विभक्तेः बहिरंगत्वम्? तर्हि उच्यते कारक विभक्तिः क्रियाम् आश्रित्य जायमाना वर्तते। क्रियाम् आश्रित्य जायमाना वर्तते कारक विभक्तिः। कारकम् इत्युक्ते जनकम्, क्रिया इत्युक्ते जन्या, कारकम् इत्युक्ते साधकम्, क्रिया इत्युक्ते साध्या। तर्हि साध्य साधकयोः, साध्य साधनयोः परस्परम् आकांक्षा भवति। साधनं साधकं कारकं वा क्रियाम् इत्युक्ते साध्यां जन्यभूतां क्रियाम् आकांक्षते। क्रिया जनकं कारकं साधकं वा आकांक्षते। कारकस्य आकांक्षा भवति अहं जनकः। कारक इत्युक्ते जनकः। तर्हि अहं जनकः, तर्हि मे जन्या क्रिया का? यतोहि जन्यत्वं विना जनकत्वं न उपपन्नं भवति। यथा पुत्रत्वं विना पितृत्वं नोपपन्नम्। यदा कस्यचित् पुत्रः नास्ति तर्हि स पिता इति व्यवहार भाग न भवति। स पुत्रः अस्ति तर्हि तस्य जनकः पिता न स्यात्, तर्हि स पुत्र इति व्यवहार भाग एव न स्यात्। अतः इदं नित्यसाकांक्षस्थलम्। यत्र निरूपकांशस्य नित्यम् आकांक्षा जायते तादृशस्थलं नित्यसाकांक्षम्। तर्हि अत्रापि प्रकृतस्थले कारकम् इत्युक्ते जनकम्। यतोहि भवद्भिः कारकस्य लक्षणं क्रियाजनकत्वं कारकत्वम् इति ज्ञायते एव। तर्हि क्रियाजनकः भवति कृष्णादिः, कर्तृसंज्ञकः कृष्णादिः। तर्हि जनकस्य जन्याकांक्षा वर्तते, नित्यं जन्याकांक्षा। जन्यायाः क्रियायाः जनकाकांक्षा वर्तते। अतः उभयोः नित्यसाकांक्षत्वात् तन्निमित्तं कार्यम् अंतरंगम्। यत्र पदम् आश्रित्य विभक्तिः भवति, यथा प्रकृतस्थले चतुर्थी, तत्र नमः पदार्थस्य हर्य पदार्थापेक्षा नित्यम् अपेक्षा नास्ति। शंकराय नमः, संभवाय नमः, शंभवे नमः, विष्णवे नमः, पुरुषोत्तमाय नमः, मधुसूदन, यह पदार्थः बुद्धिस्थः वर्तते तं तं पदार्थम् उद्दिश्य नमस्कारः विधातुं शक्यते। नमस्कार रूपार्थस्य नमस्कार्यापेक्षा नित्यतया नास्ति। अतः नित्य अपेक्षा नित्यम् अपेक्षितत्वाभावात् उपपद विभक्तेः बहिरंगत्वं, कारक विभक्तेः नित्यं सापेक्षत्वात् अंतरंगत्वम्। अतः अंतरंगत्वात् उपपद विभक्तिं कारक विभक्तिः बाधते। तस्मात् अधुना वैपरीत्यम् अस्ति इति वक्तुं न शक्यते। तर्हि मुनित्रयम् इत्यत्र द्वितीया एव जाता। कुतः? उपपद विभक्तेः कारक विभक्तेर्बलवत्वात् द्वितीया एव अस्ति। तदनन्तरं परिभाव्य इति शब्दः वर्तते। तदुपरि शेखरकृद्भिः विचारः क्रियते।
तदुक्तिः परिभाव्य च अत्र तया तदुक्तिः इति अस्ति। तर्हि अत्र तच्छब्देन द्वयोः ग्रहणम् अभिष्टं वर्तते, प्राचीनाचार्याणाम् एवं च मुनित्रयस्य ग्रहणम् अभिष्टं वर्तते। तदुक्ति शब्द घटक तच्छब्देन प्राचीनाचार्याणाम् एवं च मुनित्रयस्य ग्रहणम् अभिष्टं वर्तते। तर्हि प्राचीनाचार्याणां ग्रहणं कथं भवति? तच्छब्दः सर्वनाम संज्ञकः वर्तते। तर्हि सर्वनाम संज्ञक शब्दानां बुद्धिस्थत्वोपलक्षित तत्तद्धर्मावच्छिन्ने शक्तिः अंगीक्रियते। सर्वनाम शब्दानां बुद्धिस्थत्वोपलक्षित तत्तद्धर्मावच्छिन्ने शक्तिः। तर्हि यदि तच्छब्दः बुद्धिस्थस्य परामर्शकः स्यात् तथा सति भट्टोजिदीक्षितस्य बुद्धिस्थः वर्तते प्राचीनाचार्यः, तर्हि तच्छब्देन प्राचीनाचार्याणां ग्रहणं। तथा सति तदुक्तिः शब्दस्य अर्थः प्राचीनाचार्याणाम् उक्तिः परिभाव्य इत्यस्य तदानीं तिरस्कृत्य अयम् अर्थः। तर्हि प्राचीनाचार्याणाम् उक्तिः तिरस्कृत्य मया भट्टोजिदीक्षितेन इयं वैयाकरण सिद्धांत कौमुदी विरच्यते। अधुना सर्वनाम शब्दानाम् अपरोपि स्वभावः दृष्टः। सर्वनाम्नाम् उत्सर्गतः पूर्वपरामर्शित्व नियमात् सर्वनाम संज्ञकः शब्दः स्वभावतः पूर्वपरामर्शको भवति। देवदत्तः गच्छति तम् आकारय इत्युक्ते अधुना तत् शब्देन देवदत्तस्यैव ग्रहणं वर्तते, यतोहि पूर्ववाक्ये देवदत्त एव उपक्रान्तः इति पूर्वोपक्रान्तस्य देवदत्तस्य उपस्थापक एव तच्छब्दः भवति। तर्हि सर्वनाम शब्दः पूर्वोपक्रांत बोधकः अयमपि स्वभावः सर्वनाम शब्दस्य दृष्टः। तर्हि यदि सर्वनाम शब्दः पूर्वपरामर्शकः स्यात् तथा सति मुनित्रयं नमस्कृत्य तदुक्तिः इत्यस्मात् शब्दात् पूर्वोपक्रान्तं वर्तते मुनित्रयमिति, तस्यैव तच्छब्देन परामर्शः। तदानीं तस्य मुनित्रयस्य उक्तिः परिभाव्य इत्यस्य अर्थः विचार्य अयम् अर्थः स्यात्। मुनित्रयस्य उक्तिः परिभाव्य इत्युक्ते विचार्य। तर्हि एतेन इदम् आगतं यदा तच्छब्देन प्राचीनानां परामर्शः तदा परिभाव्य इत्यस्य अर्थः तिरस्कृत्य, तच्छब्देन यदा मुनित्रयस्य परामर्शः तदा परिभाव्य इत्यस्य अर्थः सम्यक् विचार्य सम्यक् आलोच्य अयम् अर्थः। इदानीं भवतां प्रश्नः स्यात् यत् परिपूर्वक भू धातुः तिरस्कारार्थक एव अस्ति, अनादरो परिभवः परिभावस्तिरस्क्रिया। तर्हि अनादरो परिभवः परिभावस्तिरस्क्रिया इति कोशवचनेन परिपूर्वक भू धातुः तिरस्कारार्थक एव। तर्हि परिभाव्य इत्यस्य तिरस्कारार्थकत्वं तु उचितं, किन्तु विचारार्थकत्वं नोचितं। तर्हि तस्य समाधानं शेखरकृद्भिः वक्ष्यते धातूनाम् अनेकार्थत्वात्। परिपूर्वक भू धातुः तिरस्कारार्थकः सन्नपि विचारार्थकः भवितुमर्हति धातूनाम् अनेकार्थत्वात्। अनेकार्थकाः धातवः भवन्ति इत्यत्र किं प्रमाणं?
तर्हि परौ भुवोऽवज्ञाने इति सूत्रे अवज्ञान ग्रहणमेव प्रमाणम्। कथम? परिपूर्वक भू धातुः यदि सर्वदा तिरस्कारार्थक एव स्यात् तर्हि परौ भुवोऽवज्ञाने इति सूत्रे अवज्ञान ग्रहणं व्यर्थं स्यात्। तस्य कः अर्थः? परि उपसर्ग पूर्वक भू धातोः अवज्ञाने अर्थे वर्तमानात् परि उपसर्ग पूर्वक भू धातोः घञ् प्रत्ययः। तर्हि अवज्ञान इति विशेषणं भू धातौ प्रदत्तं वर्तते। विशेषणम् इतर व्यावर्तकम् एव भवति। यदि परि उपसर्ग पूर्वक भू धातोः तिरस्कार रूपः एक एव अर्थः स्यात् तर्हि तदतिरिक्तः कश्चन अर्थ एव नास्ति। अर्थस्य तदतिरिक्तार्थस्य अभावात् तद्व्यावृत्त्यर्थं परौ भुवोऽवज्ञाने इति सूत्रे अवज्ञान ग्रहणं व्यर्थम्। तदेव ज्ञापयति यत् धातूनाम् अनेकार्थकत्वम्। तर्हि अधुना परि उपसर्ग पूर्वक भू धातोः तिरस्कारातिरिक्तः अन्योपि अर्थः संभवति। तद्व्यावृत्त्यर्थं परौ भुवोऽवज्ञाने इति सूत्रे अवज्ञान ग्रहणम् आवश्यकम्। अतः परौ भुवोऽवज्ञाने सामर्थ्यात् धातूनाम् अनेकार्थकत्वं वक्तुं शक्यते। एवञ्च तच्छब्देन यदा मुनित्रयस्य परामर्शः तदा परिभाव्य इत्यस्य सम्यक् विचार्य अयम् अर्थः उचित एव। एकवारं शेखर पंक्तिं पठामः। परिभाव्य तच्छब्दस्य बुद्धिस्थ परामर्शकत्वात् प्राचाम् उक्ति तिरस्कृत्य इत्यर्थः। मुनित्रयोक्तिर विचार्य इत्यर्थो वा परिभावस्तिरस्क्रियेति कोशात् तिरस्कारार्थकस्य धातोर् विचारार्थकत्वेपि न बाधकम् धातूनाम् अनेकार्थत्वात् अतएव परौ भुवोऽवज्ञाने इति संगच्छते इति शेखर पंक्तिः। अस्याः पंक्तेः व्याख्यानं संजातम्। अधुना छात्राणां कश्चन प्रश्नः स्यात् तर्हि कृपया छात्राः विद्वांसः वा प्रार्थ्यन्ते यत् ते स्वकीयं प्रश्नम् उपस्थापयन्तु इति। आं महोदय, मम एकः प्रश्नः अस्ति। हाँ, साधु वदन्तु। महोदय, भवद्भिः ह्यः वर्गे उक्तमासीत् यत् नागेशभट्टः महोदयः यदा तस्य भोजनव्यवस्था अपि नासीत् तदा सः एकस्मिन् मन्दिरे एव निवसन् आसीत्, परन्तु तस्य मन्दिरस्य नाम किमस्ति तत् एकवारम् उच्यते चेत् वरं भवति। काश्यां वर्तते बागीश्वरी मन्दिरम्। अस्तु महोदय। काश्यां जयत्पुरा अस्ति। तत्र जयत्पुरा मध्ये एव नागकूपः अस्ति। नागकूपः तत्रैव उपविश्य भगवान् पतञ्जलिः महाभाष्यम् अलिखत्। नागकूप इति वर्तते। तत्पार्श्वे एव वागीश्वरी इति मन्दिरमस्ति, सिद्धपीठं। तत्रैव नागेशः निवसति स्म, छात्रान् पाठयति स्म च। महोदय, हरि ओम। नमो नमः। हाँ, हरि ओम। हरि ओम। हाँ, श्रूयते वा? हाँ, श्रूयते श्रूयते। हाँ महोदय, भवता तत्र उक्तं नमः शब्दः अर्थोद्ग्रहणेन अनर्थकस्य इति परिभाषया अर्थवान् नमः शब्दस्य ग्रहणम् इति पूर्वपक्षिणा उक्तम् इति उक्तं। साधु। तत्र समाधानं किं दत्तम् एकवारं? नमः स्वस्ति सिद्धान्तिना उच्यते नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च इति सूत्रे नम इति विशिष्ट रूपोपादानम् एव नास्ति। कथं?
यदा विशिष्ट रूपोत्पादानं स्यात् तदा न अ म अ विसर्गः एतादृशी यदा अनुपूर्वी स्यात् तदा एव चतुर्थी स्यात्। यत्र संधिः जातः नमोस्तुनन्ताय नमोस्तु तत्र न अ म अ विसर्ग इति नास्ति खलु एतादृशी आनुपूर्वी नास्ति तर्हि तत्र चतुर्थी नैव स्यात् किन्तु तत्रापि चतुर्थी इष्यते। अतः नम सूत्रे नमः इति विशिष्ट रूपोपादानं नास्ति। तत्र भवता उक्तं खलु समासः अस्ति नमस्कृत्य इत्यत्र समासः आचार्यः अस्ति। भवतां शब्दः हा न सम्यक् श्रूयते। भवता तत्र उक्तं मङ्गलश्लोके नमस्कृत्य इत्यत्र समासः अस्ति। हा समासः अस्ति। हा तत्र तत्र किमपि उक्तम् अश्वगन्धः इत्यत्र किमपि प्रसङ्गः कश्चन आगतः आसीत् तत्र एकवारं हा कथयति चेत् तत्र प्रश्नः आसीत् समासः वर्तते तर्हि समासे जहत् स्वार्थावृत्तिः अङ्गीक्रियते विशिष्टस्यैव अर्थवत्वं तदघटकस्य पदस्य अर्थवत्वं न स्वीक्रियते वैयाकरणैः। समासे विशिष्टे एव शक्तिः स्वीक्रियते। तर्हि अधुना नमस्कृत्य घटक नमः शब्दः अर्थवान् एव नास्ति अतः अर्थवन् नमः शब्द योगाभावात् चतुर्थी विभक्तेः प्राप्ति न वर्तते। तस्य समाधानम् उक्तं यत् जहत् स्वार्था वृत्तिः कुत्र स्वीक्रियते यत्र अवयवार्थस्य समुदायार्थेन साकं विरोधः भवति। जहत् स्वार्था तु तत्रैव रूढिर्यत्र विरोधिनी। यत्र अवयवार्थस्य समुदायार्थेन रूढ्यर्थेन सह विरोधः तत्रैव जहत् स्वार्थः स्वीक्रियते। यथा अश्वगन्धा अश्वगन्धा इति शब्दस्य अवयवार्थः अश्वशाला समुदायार्थः औषधी विशेषः तर्हि अवयवार्थस्य समुदायार्थेन साकं विरोधः अस्ति इति कृत्वा तत्र जहत् स्वार्था वृत्ति अश्वगन्धा शब्दे समस्ते पदे स्वीक्रियते। यत्र अवयवार्थस्य समुदायार्थेन साकं विरोधः नास्ति राजपुरुषः तत्र जहत् स्वार्था वृत्ति नैवाङ्गीक्रियते। अवगतम्? आं स्पष्टं महोदय धन्यवादः। अन्येषां वर्तते प्रश्नः? आं महोदय मम एकः पुनः प्रश्नः हाँ अस्ति। हाँ वदन्तु वदन्तु। महोदय कारकविभक्तेः लक्षणं भवद्भिः उक्तमासीत् परन्तु पुनः एकवारम् उच्यते चेत् वरं भवति महोदय। क्रियाकारक भाव संबंधोपस्थापिका विभक्ति कारक विभक्ति। अवगतम्? आं महोदय क्रियाकारक भाव संबंधोपस्थापिका विभक्ति कारक विभक्ति। अस्तु महोदय धन्यवादः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमामि।